प्रातः स्मरामि ललिता वदनारविन्दम् बिम्बाधरं मृदुल मौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वल फालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्लीं रत्नाङ्गुलीय लसदङ्गुलि पल्लवाढ्याम् माणिक्यहेम वलयाङ्गद शोभमाना पुण्ड्रेक्षु चापकुसुमेषु सृणिर्ददाना प्रातर्नमामि ललिता चरणारविन्दम् भक्तेष्टदान निरतं भवसिन्धुपोतम् पद्मासनादि सुरनायक पूजनीयम् पद्माङ्कुशध्वज सुदर्शन लाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्य विभवां करुणानवद्याम् विश्वस्य सृष्टि विलयस्थिति हेतुभूताम् विश्वेश्वरीं निगम वाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनामा कामेश्वरीति कमलेति महेश्वरीति श्रीसाम्बवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्या